तदनन्तरं प्रथम निर्णायक महोदय श्रीमंत राजधर मिश्र महाभागः महोदयस्य स्वागतार्थम् अहम् आह्वयामि प्रियं जैनः। भवान् अत्र आगत्य महोदयस्य स्वागतं कुर्वन्तु। सर्वे छात्राः करतालध्वनिना अनुवादनं करोतु। अस्य प्रत्यक्तः सर्वे करतालध्वनिना स्वागतं कुर्वन्तु। अस्याः प्रतियोगितायाः संदर्भे केचन निर्देशाः अवधान्तव्यः। वार्तालापं न करणीयः। प्रतियोगिता प्रारम्भम् अभवत्। वक्तः कृते निर्देशः अस्ति सर्वे वक्तृभिः अग्रिम पंक्तौ उपवेशनीयम्। सर्वेभ्यः वक्तृभ्यः स्वविषयं प्रस्तुतं 4 निमेषाणां समयसीमा अस्ति। प्रथम घंटानादः 3:30 निमिषे तथा द्वितीय 4 निमेषे भविष्यति। यदि कोऽपि वक्ता समयसीमायाः उल्लङ्घनं करोति चेत् तस्य अंकः अध्यक्षमहोदयः न्यूनं कर्तुं स्वतन्त्रम् अस्ति। इदानीं प्रतियोगिताः प्रारम्भं कुर्मः। प्रतियोगिताः प्रारम्भे मङ्गलाचरणस्य आवश्यकता वर्तते। तदर्थम् अहम् आह्वयामि सौरभ जैनः। सौरभ जैन अत्र आगत्य तदनन्तरं प्रथम वक्ता रूपेण शास्त्री प्रथम वर्ष छात्र अर्पित जैन सिद्धो भवतु अत्र आगन्तुं। सौरभ जैन। रमो अरिहन्तारं रमो सिद्धारं रमो आयरियारं रमो वज्रायारं रमो लोये सविसाहुरम्। ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिना कामिदं मोक्षिदं चैव ओंकाराय नमो नमः। अज्ञानतिमिरान्धानां ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। आत्मज्ञानं स्वयं ज्ञानं ज्ञानादन्यत् करोति किं परभावस्य कर्तात्मा मोहोऽयं व्यवहारिणः। जय जिनेन्द्र। बहु बहु धन्यवाद सौरभ जैन। द्वितीय निर्णायक महोदय शांतिकुमार महोदय अत्र आगतवन्तः। तस्य स्वागतार्थम् अहम् आह्वयामि त्रिशांत जैनः। सर्वे छात्राः करतालध्वनिना स्वागतं कुर्वन्तु। इदानीम् अहं प्रथम वक्तारम् अर्पित जैनं स्वविषयम् अत्र उपस्थापयितुम् आकारयामि। आगामी वक्तारं ऋषभ जैनः च सिद्धं भवतु निवेदयामि। ओम नमः सिद्धेभ्यः। देव पूजा गुरुपास्ति स्वाध्यायः संयमस्तपा
दानं चेति गृहस्थानां षट्कर्माणि दिने दिने। आदरणीय अध्यक्ष महोदयाय, निर्णायक महोदयाय, सर्वेभ्यः च नमो नमः। अद्य वैचारिक संस्कृत संभाषणे मम विषय षट् आवश्यकस्य निरूपणम्। अद्य अहं त्रीणि बिन्दूना मम विषयं षट् आवश्यकं निरूपयिष्यामि। सर्वप्रथमः आवश्यकं नाम किं? यत् अवश्यमेव कर्तव्यम् इति आवश्यकम्, अर्थात सम्यक् दृष्टेः आत्मशुद्धिनः सार्धं यत् शुभविकल्पं जायते, शुभविकल्पं सम्पद्यते, तस्य नाम तत् नाम वा एव व्यवहार आवश्यकम्। आम्। तदनन्तरं यत् सम्यक् दृष्टिः आत्मशुद्धि भवति सा निश्चय आवश्यकम्, अर्थात यत् आवश्यकतायाः करोति सा आवश्यकम्। अर्थात अस्माकं आवश्यकता एकमात्र सुखोपायः, मुक्तिः एकमात्र आवश्यकः वर्तते। तो सर्वप्रथमः आवश्यकता तु मोक्षोपायो अस्ति। तदनन्तरं द्वितीयतः आवश्यकं कति भेदः? षट् आवश्यकं भवति। प्रथमतः देवपूजा, देवस्य पूजा इति देवपूजा। देवानां गुणानां पूजा एव देवपूजा भवति। देवानां गुणानां कथं पूजा? यथा भगवान् स्वरूपमस्ति तथा एव मम स्वरूपमस्ति इति देवपूजा। अत्र देवस्य को अर्थः? अत्र देवस्य नाम यः वीतरागी सर्वज्ञ हितोपदेशो भवति, तस्य देवस्य पूजा इति देवपूजा। द्वितीयतः गुरुपूजा, गुरुः पूजा इति गुरुपूजा, अर्थात यः आरम्परिग्रहरहिता ज्ञान ध्यान तपोरक्ता एषा एव गुरुपूजा। अर्थात गुरूणां स्वरूपं ज्ञात्वा गुरुः उपासना इति गुरुपूजा। तृतीयतः स्वाध्यायः, स्वस्य अध्ययनम् इति स्वाध्यायः, अर्थात येन शास्त्रेण स्वस्य अध्ययनं जायते, अर्थात शास्त्राणां पठनं पाठनम् इति स्वाध्यायः। स्वाध्याय एव परमो धर्मः इति उक्तिः अस्ति। चतुर्थतः संयमः, संयमः, अर्थात परद्रव्येभ्यो पंचेन्द्रिय विषयेभ्यो विरक्त्वा आत्मानं गमनम् इति संयमः। संयमेन विना मनुष्यः पशुवदस्ति, संयमाय ऋते नामुक्ति। पंचमतः तपः, स्वरूपे प्रतपनम् इति तपः, अर्थात इच्छा निरोधा तपः इति तत्वाद सूत्रे आचार्य महास्वामी भी कथ्यते। अर्थात स्वविकल्पानां निरोधनम् इति तपः, तपसा निर्जरा भवति। अन्ततः दानं, स्वपर अनुग्रहाय धनादिं याचनम् इति दानं। दानानि चत्वारि: ज्ञानदान, अवयदान, औषधिदान, आहारदानानि इति। अर्थात ज्ञानदान एव सर्वदानेषु श्रेष्ठम् अस्ति। ज्ञान एव मम स्वरूपम् इति, अतएव ज्ञान एव श्रेष्ठधर्मम् अस्ति। ये जनाः षट् आवश्यकं न पालयन्ति तेषां जीवनं निरर्थका, तेषां गृहस्थ आश्रमः धिक्। अर्थात वयम् आवश्यकताः एकमात्र शुद्धात्मा वर्तते। येन कारणेन शुद्धात्मा प्राप्ति भवति, तस्य नाम आवश्यकम्। आवश्यकेन वयं मुक्ति रूपी लक्ष्मी प्राप्नोतु शक्नुवन्तः। यथा व्यवहारया अहं कथितवान्, तेषु परद्रव्यं सहायता वर्तते। अतः परद्रव्येन भिन्न वयम् आत्मानं ज्ञातव्यः इति विरमामि। सर्वेभ्यः नमो नमः। क्षमा चाहूँगा। हमारे बीच आज की सभा के मुख्य अतिथि आदरणीय माननीय श्रीमान सुरेंद्र कुमार जी पाटनी जी हमारे बीच पधारे हैं। मैं निवेदन करूंगा कृपया यहाँ मंच पर विराजमान हो।
आज की इस सभा के मुख्य अतिथि आदरणीय श्रीमान सुरेंद्र कुमार जी पाटनी कृपया मंच पर आसीन हो। मैं उनके स्वागत सम्मान के लिए निवेदन करता हूं भाई शैलेश घोड़के कोई कि वे आएँ और आदरणीय श्रीमान सुरेंद्र कुमार जी पाटनी जी का तिलक लगाकर और अंग वस्त्र पहनाकर उनका स्वागत और उनका अभिनंदन महाविद्यालय परिवार की ओर से करें। हम सभी कर्तध्वनि से अभिवादन करें। पुनः प्रतियोगिता के संचालन के लिए निवेदन करता हूं शास्त्री तृतीय वर्ष के संचालक भाई बाहुबली जैन को। अर्पित जैन शोकी विषय निपुणतया प्रस्तुतः भवन्तः सर्वे कर्तलध्वनि अस्य उत्साह वर्धितुम्। ऋषभ जैन स्वविषयम् अत्र उपस्थायितुम् आकारयामि। आगामी वक्तारौ जिनेन्द्र जैन च सिद्धं भवितुं निवेदयामि। ओम नमः सिद्धेभ्यः। सम्माननीय मंचासीना सभासदाश्च, मम विषयः चतुर्विधम् अज्ञानम् अस्ति। इदम् अज्ञानम् अल्पं ज्ञानं नास्ति, इदं विपरीत ज्ञानं वर्तते। कस्मात् विपरीतं? वस्तुस्वरूपात्। अर्थात् यथा वस्तुस्वरूपं स्यात् तथा न ज्ञात्वा अन्यथा ज्ञानम् इति विपरीत ज्ञानम् इति अज्ञानम्। इति अज्ञानम वस्तुस्वरूपात् विपरीतम ज्ञानम। इदम अज्ञानम विपरीततया तु एकमेव, परंतु प्रकटतया चतुर्विधम। एकत्वम, ममत्वम, कर्तृत्वम, भोक्तृत्वम च। प्रथमम एकत्वम। आत्मनः परेण सह एकत्वम नास्ति। एवं सति अपि परद्रव्येण, परभावेन, परनिमित्त स्वभावेन च सह आत्मनः एकत्वम स्थापनम इति एकत्व ज्ञानम। कुंदकुंद आचार्यस्य शब्देषु कम्मेणो कम्ममीय अहम इति अहकम च कम्मणो कम्मम इति एकत्व ज्ञानम। परंतु यथार्थतया तु इदम अस्ति यत् इह कथम अपि न आत्मा अनात्मा साकम एकः किल कलयति काले क्वापि तादात्म्य वृत्तिम्। इदम यथार्थतया विपरीतात् एव इदम एकत्वम अज्ञान रूपम अस्ति। द्वितीयं ममत्वम। परस्मिन् इदम मम इति ममत्वम। अर्थात यह खलु मम नास्ति तम आत्मनः ज्ञानम इति ममत्वम। तर्हि किं मम? तो मम यह कदापि न गच्छति, कुत्रापि च न आगच्छति, सः मम। अस्मात् कारणात् अनंत गुण, अनंत गुणात्मक अखंड पिंड चैतन्य आत्मा एव मम, अर्थात अहमेव मम। परस्य परेण सह किंचिदेव संबंध नास्ति। संबंध शक्तौ अपि स्वस्वामित्व संबंधस्य एव वार्ता अस्ति। तर्हि किं किं मम नास्ति? आचार्याः स्पष्टतया उद्घोषयन्ति यत् नास्ति नास्ति मम कश्चन मोह। एवं नथ्यमं धम आदि वर्णादि 39 भावानि अपि मम नास्ति। अहम तु एक प्रत्यगात्मा। स्वस्मिन् इदं ममत्व अभावात् एव परस्मिन् ममत्वं भवति, अतः इदं ममत्वम् अज्ञान रूपं स्यात्। तृतीयं कर्तृत्वम्। अहम परम करोति इति कर्तृत्वम्। कर्ता कः? यह परिणमति स कर्ता। अस्मात् प्रत्यक्ष पर देहयोः कर्तृत्वस्य निराकरणं भवेत्। एकः प्रश्नो भवति यत् आत्मा विकारस्य कर्ता स्यात् वा न स्यात्। पर्याये विकारः सति अपि आत्मा स्वयं विकार रूपा न भवति, अतः आत्मा तत्कर्ता न स्यात्। तथा व्याप्य व्यापकतायां सति एव कर्ता कर्मत्वं भवति। विकारस्य व्याप्य व्यापकत्वं तु विकारेण सह एव संभवति, अतः विकारस्य कर्ता विकार एव न आत्मा।
आत्मनः अकर्तृत्व शक्ति ही विकारस्य अकर्तृत्वं घोषयति, कर्तृत्व शक्ति च निर्मल पर्याय से कर्ता घोषयति। तथा तदुपरि समय सारस्य 20-300 गाथायां प्रोक्तं यत् निर्जरा मोक्षौ अपि आत्मा न करोति जानाति मात्रम् इति कर्तृत्व तद्विपरीतात् कर्तृत्वज्ञानम्। यथा कर्तृत्वज्ञानं तथा एव यथा कर्तृत्वज्ञानं नास्ति, यथा परेण सह कर्तृत्वं नास्ति तथा परेण सह भोक्तृत्वमपि नास्ति। एतानि चत्वारि अज्ञानानि असद्भूत आत्मविकल्पाः सन्ति। येषाम् अज्ञानानां नाशस्य उपायः एकमात्र भेद विज्ञानम् एव भवेत्। अर्थात नास्ति सर्वोपि संबंधः परद्रव्यात्म तत्वयोः इति वस्तुस्वरूपस्य पुनः पुनः अनवर्तम अभ्यासेन एव इति अज्ञानं नश्यति। कथं पुनः पुनः किमर्थं? यतो हि अनंत भवानाम अज्ञानम एक भवे नश्यति, एक भवे नष्टुम, अनंत भवानाम अज्ञानम एक भवे नष्टुम अनंत पुरुषार्थमेव आवश्यकम्। अतः अनंत पुरुषार्थम कृत्वा अज्ञानम नश्यति। वयं सर्वे स्व अज्ञानम नश्येम। धन्यवाद। ऋषभ जैन स्वकीय विषय निपुणतया प्रस्तुतः। जिनेन्द्र जैन स्वविषयम् अत्र उपस्थायितुम् आकारयामि। आगामी वक्ता शुभम मडावरा सिद्धं भवितुं निवेदयामि। ओम नमः सिद्धेभ्यः। नमः सभायै सभावेश्च। अद्य अहं भवतां समक्षं सर्वज्ञस्य सिद्धि इति विषयं प्रस्तुतं करिष्यामि। सर्वज्ञस्य सिद्धि प्राक् का सर्वज्ञ इति अवश्यं ज्ञातव्यं। या लोकत्रयस्य कालत्रयस्य च सर्वाणि द्रव्याणि तेषां गुणान् तेषां पर्यायान् युगपत् प्रत्यक्षं जानीते सा सर्वज्ञ। सर्वं जानीते इत्यर्थे सर्वपदात् ज्ञा धातु का प्रत्ययन निष्पन्ना सर्वज्ञ शब्द। तदनन्तरं प्रश्ने का उत्पद्यते वयं सर्वज्ञं मन्यामहे तर्हि सर्वज्ञस्य सिद्धि का आवश्यकता तद उच्यते। सर्वज्ञ विषये सर्वज्ञवादी असर्वज्ञवादी चेति दो अभिमते दृष्टिगोचरे भवतः। चार्वाका मीमांसका बौद्धाश्च असर्वज्ञवादिना सन्ति। ते सर्वज्ञस्य अस्तित्वं न मन्येते। अतः सर्वज्ञस्य सिद्धि आवश्यकी संजायते। अथा च अत्र प्रस्तूयते को अपि जना कथयति नास्ति सर्वज्ञ तद अनुपलब्धे तम अहं पृच्छामि किम अस्मिन् देशे अस्मिन् काले सर्वज्ञ नास्ति उत सर्वेषु देशेषु सर्वेषु कालेषु वा अस्मिन् देशे अस्मिन् काले इति उच्यते चेत तत् सत्यं। सर्वेषु देशेषु सर्वेषु कालेषु इति उच्यते चेत लोकत्रयं कालत्रयं च ज्ञातं किं भवता। यदि ज्ञातं भवता तर्हि भवानेव सर्वज्ञ। यदि न ज्ञाता कथं शक्नोति निषेधं कर्तुं। सा च सर्वज्ञ अनुमानेन सिद्ध्यति। तच्च अनुमानम् इति यत् सूक्ष्म परमाणुवादया अंतरिता रामादया दूरा मेरवादया पदार्थः
कश्चित् प्रत्यक्षा सन्ति मेरवादया परमाणवादया रामादया वयं प्रत्यक्षेन द्रष्टुं न शक्नुमः वयं तर्हि अनुमानेन जानीमः तर्हि तस्य ज्ञाता अपि भवेत् सः सर्वज्ञः सः प्रत्यक्षेन जानीते इति अनुमानेन सर्वज्ञ सिद्धि सम्यक् प्रकारेण भवति परमाणवादया अनुमानेन ज्ञायन्ते इति हेतु असिद्धा नास्ति सर्वेषामपि विरोधाभावात् मन्यते। तदनन्तरं प्रश्ने का उत्पद्यते सा का सर्वज्ञा सा सर्वज्ञा अरण्ये भवति कथं निर्दोषत्वात् निर्दोषत्वं कथं यतो हि तस्य वचनानि युक्तिशास्त्र अविरोधिनी सन्ति तस्य केनापि प्रमाणेन तानि न बाध्यन्ते अतः सर्वज्ञे अस्ति और सा सर्वज्ञा अरण्ये भवति। अन्ते वयं सर्वज्ञस्य स्वरूपं ज्ञात्वा सर्वज्ञस्य स्वरूपं सर्वज्ञ स्वयं गृहीत्वा सुखं प्राप्नोति इति मंगलभावनया विरमामि। वक्तारः दृष्ट्वा न वदन्तु भाषण प्रतियोगिता अस्ति दृष्ट्वा न वक्तव्यं यथा मनसि विचाराः जायन्ते तथैव वक्तव्यम्। स्वयं जैनः स्वविषयम् अत्र उपस्थायितुम् आकारयामि आगामी वक्तारम् अंकित जैन च सिद्धं भवितुं निवेदयामि। ओम नमः सिद्धेभ्यः। सम्माननीय सभापति महोदय आदरणीय सभासदस्य अद्य संस्कृत भाषा भाषणस्य प्रतियोगितायै मम न्यायविद्यायाः उपयोगिता विषयम् अङ्गीकृतम् इति वक्तुम् इच्छामि। सर्वप्रथमम् अस्य संसारे सर्वे जीवा दुःखः परिवर्ता अस्ति अस्य मूल कारणम् अज्ञानम् अर्थात् मिथ्या ज्ञानम् अस्ति परन्तु अस्य निवृत्ति मूलं ज्ञानम् अर्थात् सम्यक् ज्ञानं भवति। सम्यक् ज्ञानम् अर्थात् समीचीनं ज्ञानं भवति। समीचीनं ज्ञानं न्यायविद्याद्वारा सम्भवति। न्यायविद्या विना समीचीनं ज्ञानं न भवति। कथयति यत् कि न्यायविद्या ही सर्वविद्यानां मूलम् अर्थात् न्यायविद्यायां ही सर्वविद्यानां मूलम् अस्ति। प्रदीपा सर्वविद्यानाम् उपाया सर्वकर्मणाम् आश्रयाणां सर्वधर्माणां स्वासन्दन्वीक्षकी मता अर्थात् न्यायविद्याया सर्वविद्यानां मूलम् अस्ति। न्यायविद्यां न पठन्तु तो किं समीचीनं किम् असमीचीनं वा कस्य निर्णयः करोति। निर्णयं न करोति तो कस्य तत्त्वं श्रद्धानं करोति अर्थात् न्यायविद्यायां विना समीचीनं तत्त्वं निर्णीतं न भवति। वयं पश्यामः न्यायः किं कथयति नियते परीक्षितते एन नियते परीक्षितते वस्तुतत्त्वम् एवं स न्यायः अर्थात् एन वस्तुतत्त्वं निर्णीतं तस्य न्यायः वस्तुतत्त्वम् शंकायाम् उपस्थिता कि न्यायस्य का उपयोगिता तो सर्वप्रथमं सर्वज्ञ अस्ति इति न्याय सिद्धि अर्थात मम पूर्वस्य वक्तया सर्वज्ञ सिद्धि न्यायं द्वारा करिष्यति। न्याय बिना प्रमाणं न मन्यते, न्यायं बिना आत्मा न मन्यते, न्यायं बिना ज्ञानं न मन्यते, न्यायं बिना कश्चित् सिद्धान्तं न मन्यते। जैन धर्म परीक्षा प्रधानम् अस्ति।
परीक्षा प्रधानमस्ति परीक्षा न्यायान द्वारा संवदी अर्थात न्यायस्य अत्यधिक उपयोगिता अस्ति। न्याय विद्यायां बिना वस्तु सत्य स्वरूपम न जानति। न्याय विद्याया असत्य निराकरणं सत्य प्राप्तुम इति उद्देश्यं भवति। न्याय विद्याया निष्पक्ष आकलनं करोति इति न्याय विद्यास्य उपयोगिता भवति। अंकित जैन सविषयम् अत्र उपस्थायितुम् आवाहयामि। आगामी वक्तारं नयन जैन च सिद्धं भवितुं निवेदयामि। ओम नमः सिद्धेभ्य। देवेंद्र चक्र महिमान ममेयमानं राजेंद्र चक्र मौनीन्द्र शिरोर्चनीयं धर्मेंद्र चक्र मधरीकृत सर्वलोकं लब्ध्वा शिवं च जिन भक्ति रूपेति भव्यः। शिव मार्गस्य च प्राप्त्यर्थे दृष्टि विषयस्य महत्वम् अस्ति। समयसार परमागमस्य अपि इति मुख्य प्रतिपाद्य बिंदु अस्ति। दृष्टि विषय इति मम विषयः। सर्वप्रथम दृष्टिः का इति ज्ञातव्यं। दृष्टि अर्थात् चक्षु नास्ति, अतः वयं तस्य वर्णादि विषय संबंधी वार्तां न करिष्यामः। अत्र दृष्टि अर्थात् सर्वार्थ सिद्धिकार पूज्यपाद आचार्य अनुसारेण दर्शन शब्द श्रद्धानार्थे अपि प्रयुज्यते। अतः मोक्ष मार्गे दृष्टि अर्थात् श्रद्धा गुणस्य पर्यायः अस्ति। या यद् द्रव्यं विषयं करोति तद् द्रव्य दृष्टेर् विषयो अस्ति। अत्र तु प्रमाण विषयभूतस्य द्रव्यस्य वार्ता नास्ति, अपितु परमशुद्ध निश्चयेन विषयभूतस्य द्रव्यस्य वार्ता अस्ति। नौ तत्त्वगतत्वेपि यदेकत्वं न मुञ्चति। नित्यं कर्म कलंक पंक विकलो देवः स्वयं शाश्वतः इत्यस्य द्रव्यस्य अत्र वार्ता अस्ति। ननु द्रव्याणि तु षट् संख्यकानि सन्ति, तर्हि कस्य द्रव्यस्य दृष्टि करणीया? तम कथयति यत् जीवादि बहिर्तच्चं हेयम् उपादेयम् अप्पणो अप्पा। अर्थात अस्मभ्यं तु एकमात्र प्रयोजनं निज आत्मतत्व रूप जीव द्रव्यमेव अस्ति। यतो हि तस्यैव आश्रयेण पर्याये सम्यक् सुखं प्राप्स्यामः। ननु को असौ शुद्धात्मा इति चेत् तस्योत्तररूपे आचार्य कुन्दकुन्ददेवः कथयति यत् नवि होदि अपमत्तो णपमत्तो जाणको दूजो भावो एवं बढ़न्ति शुद्धं णादो जूसो णादो जो एवं बढ़न्ति शुद्धं णादो जोसो दुसो चेव। अत्र तु प्रमत्त अर्थात् प्रारंभिक षड् गुणस्थानानि, अप्रमत्त अर्थात् अंतिम 8 गुणस्थानानि। ननु अप्रमत्त किमर्थम् उक्तम् इति चेत् तं कथयति यत् काञ्चित् पुरुषं पृच्छति यत् त्वं कारागृहात् कदा आगतः, तर्हि स कथयिष्यति यत् अहं कारागृहे नैव अगच्छम्। तर्हि कदा आगतः इति प्रश्नः व्यर्थः, यतो हि आगमनं तु गमनपूर्वकमेव भवति। एवमेव अत्र तु प्रमत्त अवस्था अप्रमत्त अवस्था अपि प्रमत्तपूर्वकमेव भवति। यदि तद् द्रव्यं प्रमत्त अपि न अभवत् कदापि, तदा प्रमत्त अवस्था अभाव रूप अर्थात शुभाशुभ भाव अभाव रूप अप्रमत्त अवस्था रूप किमर्थं भवितुं शक्यम्? अर्थात न। तर्हि कोऽपि पृच्छति यत् वर्तमाने तु अशुद्धता वर्तते, पंडित जयचंद छाबड़ाकर भावार्थे तस्य उत्तरः अशुद्धतायाः एकमात्र कारणं परद्रव्यस्य संयोगो अस्ति। तर्हि कश्चित् आत्मार्थी पृच्छति यत् अशुद्धतायाः मुक्ते को उपायः? तं कथयति यत् आत्मनः पर पदार्थेभ्यः अत्यंत भावत्वात् स परस्य त्याग उपादानाभ्यां शून्यः वर्तते। यस्मात् कारणात् तं पर पदार्थेभ्यः तं पर संयोगात् भिन्नः वर्तते सदा। एवं श्रद्धानं कृत्वा स्वदृष्टिम् अंतरंगे कुर्वन्नेव पर संयोगात् मुक्तिरस्ति। यथा भरत चक्रवर्ती षट्खंडे मध्ये अपि च पर संयोगात् भिन्नः वर्तते। अत्र कोऽपि पृच्छति यत् आत्मनः ज्ञायकनाम तु परद्रव्यस्य ज्ञानत्वात् अस्ति, तर्हि अनुभवकाले अपि परद्रव्यस्य ज्ञानं तु आवश्यकम् अस्ति। तं कथयति यत्
आत्मा स्वयमपि ज्ञानस्य विषयः वर्तते प्रमेयत्वात्। अनुभवकाले अपि आत्मा आत्मानं स्वयमेव जानन् इति रूपे ज्ञाने आगच्छतु। एवमेव अनुभवकाले परद्रव्येण सह ज्ञेयज्ञायक संबंधो पूर्णतः विनश्यति, एवं तं शुद्धं कथयति, एवं तं द्रव्यं पूर्णशुद्धरूपेण उपास्यमानः वर्तते। एवं वयम् इति एषः दृष्टेर्विषयो अस्ति। एवं वयम् इति दृष्टेर्विषयं ज्ञातव्या परात् च्युत्वा स्वस्मिन्नेव प्रतिष्ठित्वा सम्यक् दर्शनं प्राप्स्यामः इति भावनया सह विरमामि। धन्यवादः। धन्यवादः। इदानीम् अहम् आह्वयामि नयन जैनः। तस्य विषयः अस्ति अहिंसा परमो धर्मः। तदनन्तरम् आगमिनं वक्तारं संदीप जैनः सिद्धं भवितुं निवेदयामि। नयन जैनः। ओम नमः सिद्धिभ्यः। नमः सभायै सभाव्यश्च। अद्य प्रवर्तमान संस्कृत संभाषण प्रतियोगितायाम् अहम् अहिंसा परमो धर्म इति विषयोपरि वक्तुम् इच्छामि। सर्वे जनाः सुखम् इच्छन्ति, तत्सुखं धर्मेण एव भवति, तथा सः धर्मः अहिंसा अस्ति, अतः कथ्यति अहिंसा परम धर्मः। अहिंसां परम धर्मम् उद्घोषयति एषा सूक्ति वर्तमान काले बहु प्रचलिता अस्ति। सर्वे जनाः मन्यन्ते यत् अहिंसा परम धर्म अस्ति, परन्तु यदा प्रश्नः भवति यत् अहिंसा का अस्ति, तदा उत्तरं प्राप्यते हिंसा मा कुरु एषा एव अहिंसा। तदा पुनः प्रश्नः उद्भवति हिंसा का अस्ति, तदा उत्तरं प्राप्यते हिंसनं हिंसेति। कस्यापि पीडनं दुःखदानं वा हिंसेति कथ्यते। सर्वे जनाः हिंसा हिंसयोः स्वरूपं परानपेक्षेव निरूपयन्ति। आत्मनो अपि हिंसा भवति इति नैव प्रायः विचिन्त्यते। अतः आचार्यमृतचन्द्रः कथयति अप्रादुर्भावा खलु रागादीनां भवत् हिंसेति, तेषामेव उत्पत्ति हिंसेति जनागमस्य संक्षेपः। अर्थात आत्मनि रागद्वेष मोहादीनां भावानाम् उत्पत्ति हिंसा, तथा तेषां भावानाम् अनुत्पत्ति एव अहिंसा वर्तते। अत्र कोऽपि कथ्य शक्नोति यत् यदा अन्यजीवानां जन्ममरणेन हिंसा हिंसयोः सम्बन्धः नास्ति, तदा अन्यजीवानां घातः न करणीयः इति किमर्थं वदन्ति? मात्र परिणाममेव शुद्धं कुरु। असूत्रे आचार्यमृतचन्द्रः कथयति सूक्ष्मापि न खलु हिंसा परवस्तु निबन्धनां भवति पुंसः, हिंसाय तन्निर्वृत्ति परिणामसिद्धे तदपि कार्यः। अर्थात यद्यपि परवस्तु कारणेन रञ्चमात्रमपि हिंसा न भवति, परन्तु परिणामसिद्ध्यार्थम् अन्यजीवानां घातः न करणीयः। यदि संसारे हिंसायाः प्रसारः स्यात्, तदा न कोऽपि मनुष्यो देशो वा संसारे शान्तेन सुखेन शान्त्या च निवसति। हिंसया मनुष्यः क्रोधः क्रूरः निर्दयः भवति। हिंसके दया क्षमा प्रेम भाव उत्पन्न न भवति। अतः वयं कृते भावहिंसां विरोधिहिंसां संकल्पहिंसां आरम्भहिंसां उद्योगिहिंसां च त्यक्त्वा अहिंसाया एव पालनं करणीयः। यतोहि अहिंसया एव शत्रौ अपि मित्राणि भवन्ति। अहिंसया मनुष्यस्य आत्मा अपि सुखम् अनुभवति। अहिंसायाः प्रतिष्ठायां सर्वे सर्वत्र सा सुखं निर्भयं च विचरन्ति। अहिंसा एव धर्ममार्गः। अतः भगवान् महावीरः, महात्मा बुद्धः, महात्मा गान्धी महोदय अहिंसा एव उपदेशं दत्तवन्तः। तेषां जीवनम् अहिंसायाः प्रचारे एव व्यतीतम्। महात्मा गान्धी महोदयस्य संरक्षणे एव अहिंसा शास्त्रेण भारतवर्षं पराधीनतापाशं छित्त्वा स्वतन्त्रताम् अलभत्। अहिंसा शस्त्रेण एव भीता विदेशीया भारतं त्यक्त्वा पलायिता। अतः एषा अहिंसाया एव महिमा अस्ति।
अतः सर्वे अपि सर्वदा सर्वभावेन अहिंसां त्यक्त्वा अहिंसायाः पालनं करणीयः। स्वस्य आत्मस्य लोकस्य च कल्याणं कर्तव्यं। धन्यवादः। धन्यवादः। इदानीम् अहम् आह्वयामि सन्दीप जैनः। अस्य विषयः अस्ति प्रमाणं, तदनन्तरं सावधानं मंथन जैनः। ओम नमः सिद्धेभ्यः। सम्मानीय सभापति महोदय, उपस्थित सर्वे गुरुजना, अग्रज अनुज भ्राता भगन्या, सादर जय जनेन्द्र। प्रवर्तमान संस्कृत संभाषण प्रतियोगितायां प्रमाणस्य स्वरूपं मम विषय अस्ति। वयं सर्वे प्रमाण शब्दस्य निष्पत्ति अर्थः जानामः। प्रमाण शब्दः प्रापसर्गात् मांगमान्य धातुः लुट् प्रत्ययेन निष्पन्नः भवति। प्रमिति अनिति प्रमाणः। भारतीय परंपरायां प्रमाणाधीनो प्रमेयाधिगमः इति मन्यते, परंतु जैन दर्शने प्रमाणानयः च प्रमेयस्य ज्ञाने सहायकः कथयति। प्रमाणनयरधिगमः। इदानीं प्रमाणं किं तु आचार्य माणिक्यनंदीदेव परीक्षामक नाम ग्रंथे कथयति। स्वपूर्वात् व्यवसायं ज्ञानं प्रमाणम्। आचार्य अभिनव धर्मभूषण इति कथयति सम्यक् ज्ञानं प्रमाणम्। अन्यदर्शने अपि प्रमाणस्य स्वरूपं भिन्न भिन्नं मन्यते। यथा प्रमाणस्य प्रमेयकरणं ज्ञात्वा न्यायदर्शने इन्द्रियार्थ संबन्धः सन्निकर्षः इति प्रमाणं मन्यते। सांख्यदर्शने इंद्रियवृत्ति प्रमाणाति मन्यते। मीमांसादर्शने ज्ञात व्यापार प्रमाणाति मन्यते। इति प्रकारेण भिन्न भिन्न दर्शने भिन्न भिन्न प्रमाण स्वरूपं मन्यते। भारतीय दार्शनिकानुसारेण प्रमाण हे पदार्थस्य त्यजाय उपादेय पदार्थस्य ग्रहणाय अस्ति इति ज्ञानं क्रियते। एतस्मात् कारणात् प्रमाणः ज्ञानात्मकम् एव भवति, अचेतनात्मक इन्द्रियादि नास्ति। कथयति अपि हिताहित प्राप्ति परिहार समर्थम हि प्रमाणं तत्त्वज्ञानमेव तत्। बौद्धदर्शने अपि प्रमाणः ज्ञानात्मकम् एव मन्यते, तथापि ते निर्विकल्प ज्ञानः प्रत्यक्ष प्रमाणं मन्यते। यह जैन दर्शने समीचीनं नास्ति। जैन दर्शने सविकल्प ज्ञानः एव प्रमाणं भवति। कथं निर्विकल्प ज्ञानः एव निश्चयात्मक ज्ञानं न भवति। एतस्मात् कारणात् निर्विकल्प ज्ञानः प्रमाणं न भवति, सविकल्प ज्ञानः एव प्रमाणं भवति। अधुना एक प्रश्न उत्पन्न होती यत् जैन दर्शने प्रमाणस्य एव ज्ञानं कथयति। तो प्रमाणः ज्ञानः एव भिन्न भिन्न अस्ति या एक एव अस्ति? भिन्न भिन्न अस्ति। कथं? ज्ञानः तु संशयात्मक विपर्यात्मक अपि भवति, परन्तु प्रमाणः संशयात्मक विपर्यात्मकं न भवति। प्रमाणः तु संशयात्मक विपर्यात्मकं रहितः भवति। संशयात्मक विपर्यात्मक रहितः यह ज्ञान भवति, सा सम्यक् ज्ञानं कथयति। इति अर्थे सम्यक् ज्ञानं एव प्रमाणं भवति। प्राचीन काले अनिरुद्धद्वार सूत्रे भगवती सूत्रे च प्रमाणस्य चतुर्वेदः मन्यते। प्रत्यक्ष, अनुमान, उपमान, आगम। तत्पश्चात् आचार्य माणिक्यनंदीदेव आचार्य उमास्वामिनः प्रमाणस्य दो भेदः मन्यते, प्रत्यक्ष परोक्ष च। किं प्रत्यक्षं तु कथयति विशदं प्रत्यक्षं। यह ज्ञानः विशदः स्पष्ट निर्मला एव भवति, सः ज्ञानः प्रत्यक्ष प्रमाणं भवति। प्रत्यक्षस्य अपि दो भेदाः, साम्यवहार प्रत्यक्ष, मुख्य प्रत्यक्ष। इदानीं प्रश्नः होति किं परोक्षं तु कथयति अविशदं परोक्षं। यह ज्ञानः अस्पष्ट अनिर्मला भवति, सः ज्ञानः परोक्ष प्रमाणं भवति। परोक्षस्य अपि पञ्चभेदाः, स्मृति, प्रत्यभिज्ञान, तर्क, अनुमान, आगम। आचार्य उमास्वामिनः तत्त्वसुधामः ग्रन्थे प्रत्यक्ष परोक्षस्य वर्गीकरणं भिन्नं क्रियते। सः कथयति आद्य परोक्षं यत् मति ज्ञान श्रुति ज्ञान दो ज्ञानः परोक्ष प्रमाणः भवति च प्रत्यक्ष मन्यत्। अवधि ज्ञान मनः पर्याय ज्ञान केवल ज्ञानः, ऐसा ज्ञानः परोक्ष प्रमाणः भवति इति भेदः। वयं सर्वे अपि प्रमाणस्य स्वरूपं ज्ञात्वा पदार्थस्य सम्यक् ज्ञानं कृत्वा निःश्रेयस अभ्युदयं प्राप्य अनंत सुखस्य प्राप्तं भवति इति ब्रह्मामि। सर्वे नमो नमः।
संदीप जैन स्वकीय विषय निपुणतया प्रस्तुतः। मंथन जैन स्वविषयम् अत्र उपस्थायितुम् आकारयामि। तस्य विषयः ज्ञानेन एव सुख प्राप्ति। आगामी वक्तारम् अच्युतकान्त च सज्जा भवितुं निवेदयामि। आत्मा ज्ञानं स्वयं ज्ञानं ज्ञानादन्य करोति किं परभावस्य कर्तात्मा मोहोऽयं व्यवहारिणः। अद्यतनस्य प्रतियोगितायां संस्कृत भाषण प्रतियोगितायां ज्ञानेन एव सुख प्राप्तिः भवति इति मम विषयः वर्तते। विद्यते वा? ज्ञानेन एव सुख प्राप्ति? किं ज्ञानेन एव सुख प्राप्ति भवति? अनेके लोकाः कथयन्ति, अजैनाः च लोकाः कथयन्ति, अज्ञानिनः लोकाः कथयन्ति यत् ज्ञानेन सुख प्राप्ति न भवति, ज्ञानेन दुख प्राप्ति एव भवति। कथं ते तत् कथयन्ति? ते कथयन्ति यदि अस्माकं कश्चिदपि मातुः पितुः भ्रातुः वा दुर्घटना भवति, तस्य यदा ज्ञान भवति तदा एव अस्मान् दुःखं प्राप्नोति, वयं दुःखी भवामः। यदि तेषां दुर्घटनायाः अस्मान् ज्ञानं न भवति तर्हि वयं सुखी भवामः, वयं सुखी एव भवामः। परन्तु तदा एव अस्माकम् आचार्याः कथयन्ति कि यदा वयं तेषां दुर्घटनां जानीमः तदा तं दुर्घटनास्थलं गत्वा तस्मात् दुर्घटनास्थलात् आरोग्यस्थलं नीत्वा तेषां रक्षां कुर्मः, तदा एव तेषां रक्षा भवितुं शक्नोति। यदा वयं तस्य ज्ञानं न करिष्यामः तदा तेषां मृत्युः अपि भवितुं शक्नोति। अतः तस्य ज्ञान अत्यन्त आवश्यकम् अस्ति। अतः ज्ञानेन एव सुखप्राप्तिः भवितुं शक्नोति। यदि वयं ज्ञानं न करिष्यामः, तस्य दुर्घटनायाः ज्ञानं न करिष्यामः, तेषां मृत्युः अपि भवितुं शक्नोति। अतः वयं दुःखी एव भविष्यामः वा। तदनन्तरं अध्यात्मशास्त्रे वयं पश्यामः यत् मोक्षः कः? सुख एव मोक्षः, पूर्णसुखः एव मोक्षः, पूर्णसुखम् एव मोक्षः। मोक्षः कथं भवति? सम्यक् दर्शनेन, सम्यक् ज्ञानेन, सम्यक् चारित्र्येण इति एव मोक्षमार्गः इति आचार्य उमास्वामी मोक्षमार्गः कः इति कथयन्ति। सम्यक् दर्शन ज्ञान चारित्राणि एव मोक्षमार्गः। कः सम्यक् दर्शन? तत्त्वार्थश्रद्धानं सम्यक् दर्शनं। तत्त्वार्थश्रद्धानं कथं भवति? तत्त्वार्थश्रद्धानं तत्त्वार्थानां सम्यक् ज्ञानेन एव भवति। यदि तत्त्वार्थानां सम्यक् ज्ञानं न भवति, केषां तत्त्वार्थानां वयं श्रद्धा करिष्यामः। अतः तत्त्वार्थानां ज्ञानम् अपि अत्यन्त आवश्यकः अस्ति। यदा वयं न जानीमः यत् अहं जीवः अस्मि, सः अजीवः अस्ति, तर्हि वयं भेदविज्ञानं कथं करिष्यामः? अतः तस्य ज्ञान अत्यन्त आवश्यक वर्तते। तस्य ज्ञानेन एव दर्शनं भवति। दर्शनेन एव, सम्यक् दर्शनेन एव मोक्षमार्गः आरभ्यते। अनि मोक्षमार्गस्य मोक्षमार्गेण एव वयं सुखं कर्तुं शक्नुमः। तदनन्तरं न्यायशास्त्रे अपि आचार्य माणिक्यनन्दी कथयन्ति यत् हिताहितप्राप्ति परिहारसमर्थं हि प्रमाणं तत्त्वं ज्ञानमेव तत्। अर्थात् हितस्य प्राप्तये अथवा अहितस्य परिहारार्थं ज्ञानम् एव समर्थम् अस्ति, न च अन्यत्। ज्ञान अत्यंत सामर्थ्यवान अस्ति, यस्य सामर्थ्येन एव वयं सुखं प्राप्तुं शक्नुमः। तदनन्तरं यदा वयं कस्मैचित् धनं ददामः तर्हि अस्माकं धनं क्षयं प्राप्नोति। परन्तु
यदि वयं कस्मैचित् ज्ञानं ददामः तदा अस्माकं ज्ञानं वर्धते। अतः ज्ञानम् एव तद्वस्तु अस्ति यस्य यं दत्वा सः वर्धते न च अन्यथा। अतः ज्ञानम् अत्यन्त एव आवश्यकम् अस्ति, तेन एव सुखस्य प्राप्तिः भवति इति चेत्। भवन्तः सर्वे कर्तृध्वनिना अस्य उत्साहाय वर्धन्तु। अच्युतकान्त स्वविषयम् अत्र उपस्थायितुम् आकारयामि। तस्य विषयः मोक्षमार्गश्च। आगामी वक्तारं जितेन्द्रजैनः च सज्जं भवितुं निवेदयामि। देवेन्द्र चक्र महिमानं मेयमानं राजेन्द्र चक्रम वनेन्द्र शिरोर्चनीयं धर्मेन्द्र चक्रम धरीकृत सर्वलोकं लब्ध्वा शिवं च जिन भक्ति रूपैति भव्या। सम्मानीय सभा, मम विषय मोक्ष मार्गश्च वर्तते। पूज्यपाद आचार्य सर्वार्थ सिद्धौ मोक्षस्य स्वरूपं निरूपति यत् कृत्सन कर्म वियोग लक्षणो मोक्ष, अर्थात आत्मना संपूर्ण कर्मणाम अभावत्वात् पूर्ण निर्मल दशा मोक्षं भवति। अतएव मोक्षस्य उपाय एव मोक्ष मार्ग भवति। गद्यपिक्षोमा स्वामी आचार्य तत्वार्थ सूत्रे मोक्षस्य मार्ग निरूपति यत् सम्यक दर्शन ज्ञान चारित्राणि मोक्ष मार्ग, अर्थात सम्यक दर्शनम सम्यक ज्ञानम सम्यक चारित्रम च मोक्षस्य मार्ग भवति। अत इदानीं सम्यक दर्शनम किं भवति? एतस्मिन् प्रश्नोत्तरे रत्नकर्ण श्रावकाचार्य समन्तभद्र आचार्य निरूपति यत् श्रद्धानं परमार्थानाम् आप्तागम तपोवृतां त्रिमूढमूढपष्टांगम सम्यक दर्शनमस्मयम्, अर्थात सम्यक देवशास्त्र गुरूणाम् अष्ट अंग सहितं मूर्ता रहितं यथार्थ श्रद्धानं सम्यक दर्शनं भवति। व्याकरण शास्त्र अनुसारे दर्शन शब्दस्य व्युत्पत्ति भवति यत् पश्यति अनेन इति दृष्टिमात्रं वा दर्शनम्। तत्वार्थ सूत्रे अपि गद्यपिक्षुमा स्वामी आचार्य सम्यक दर्शनस्य स्वरूपं निरूपति यत् तत्वार्थ श्रद्धानं सम्यक दर्शनम्, अर्थात जिनेन्द्र कथितानां जीव अजीव आश्रव बंध संवर निजरा मोक्षाश्च एषां सप्त तत्वानां यथार्थ श्रद्धानं सम्यक दर्शनं भवति। पुरुषासिद्धि उपाय अपि अमरचंद आचार्य एषां सप्त तत्वानां यथार्थ श्रद्धानं सम्यक दर्शन इति सिद्ध्यति। अत सम्यक ज्ञानं किम्? इदमाह अन्यूनम अनतिरिक्तम याथा तथ्यम विना च विपरीतात् निस्संदेहम वेद यदा हुस्तच ज्ञानम आगमिना, अर्थात यह वस्तु स्वरूपम अन्यूनम अनतिरिक्तम याथा तथ्यम विपरीतात् विना च निस्संदेहम जानाति स सम्यक ज्ञानम भवति। व्याकरण शास्त्र अनुसारे ज्ञान शब्दस्य व्युत्पत्ति भवति यत् ज्ञायते अनेन इति ज्ञप्ति मात्रं वा ज्ञानम्। सम्यक दर्शने सम्यक ज्ञाने च कारण कार्य संबंधो भवति। सम्यक दर्शनम कारणम सम्यक ज्ञानम च कार्यम भवति। यह सम्यक दर्शनम सम्यक ज्ञानम प्रकटयति स राग द्वेषौ अपाकर्तुं सम्यक चारित्रं प्रतिपालयति। अत किं सम्यक चारित्रं? प्रोक्तं च हिंसा नरचौर्यभ्यो मैथुन सेवा परिग्रहाभ्यां च पाप प्रणालिकाभ्यो विरति संज्ञस्य चारित्रम्, अर्थात पाप प्रणालिकाभ्या या हिंसा अनृत चौर्य मैथुन सेवा परिग्रहाभ्यां विरति स एक देश सर्वदेश रूपेण सम्यक चारित्रं प्रतिपालयति। व्याकरण शास्त्र अनुसारे चारित्र शब्दस्य व्युत्पत्ति भवति यत् चरते अनेन इति चरण मात्रं वा चारित्रम्। सम्यक दर्शनं सम्यक ज्ञानं सम्यक चारित्रं च श्रेयस्करं वर्तते। प्रोक्तं च श्लोकं न सम्यक तु समं किंचित त्रैकालेत्र जगत्यपि श्रेयाश्च मिथ्यात्व समं नान्यत् तनुभृताम्, अर्थात ये संपूर्ण भूतल लोके सम्यक दर्शनम सम्यक ज्ञानम सम्यक चारित्र एव अन्य किमपि न वस्तु भवति यत् श्रेयस्करं वर्तते। मिथ्या दर्शन मिथ्या ज्ञान मिथ्या चारित्राणि एव अन्य किमपि न भवति यत् अश्रेयस्करं वर्तते। अत्रिषु प्रथमं किम् आचरणीयं? निरूपति यत् दर्शनं ज्ञान चारित्रात् साधिमानम् उपाश्नते दर्शनं कर्णधारं तन् मोक्ष मार्गे प्रचक्षते, अर्थात सम्यक ज्ञान सम्यक चारित्रस्य अपेक्षया सम्यक दर्शनम उत्कृष्टतां प्राप्नोति। अत एतत् मोक्ष मार्गे कर्णधारं भवति। निष्कर्षता सम्यक दर्शनम सम्यक ज्ञानम सम्यक चारित्रं मोक्षस्य मार्गः भवति तथा कृत्सनकम वियोग लक्षण मोक्ष भवति इति सिद्ध्यति। धन्यवादः।
जिनेन्द्रजैनः स्वयशम् अत्र स्थापितुम् आह्वयामि। आगमनं वक्तारं जिनेश जैनः सिद्धं भवितुं निवेदयामि। जितेन्द्रजैनः। नमः सभायै समाभ्याश्च। अहं संस्कृतसम्भाषणे परोपकार विषये चर्चां करोमि। तो तर्हि एकं प्रश्नः अस्ति परोपकारः का अस्ति। उत्तरमस्ति परेषाम् उपकारः परोपकारो अस्ति। अन्येभ्यो जीवेभ्यो मनुष्येभ्यो वा तेषां हितसम्पादनार्थं यत् किञ्चित् दीयते तेषां वा साहाय्यं क्रियते तत्सर्वं परोपकार शब्देन ग्राह्यते। संसारे परोपकार एव सगुणो विद्यते। येन जीवेषु मनुष्येषु वा सुखस्य प्रतिष्ठा वर्तते। धर्म सेवाया भावना, धर्म भक्ति भावना, दीनोद्धारण भावना, परोपकारता, सहानुभूति गुणस्य सत्ता च परोपकार गुणस्य ग्रहणेनैव भवति। परोपकार करणेन हृदय पवित्रं सत्यभाव समन्वितं विरयोपेतं सरलं सदयं च भवति। परोपकारणेव सज्जनाः प्रसन्ना भवन्ति। प्रकृतिरपि परोपकारस्य शिक्षां ददाति। यथा सूर्यः तपति, चन्द्रः ज्योतिषां वितरति, वृक्षाः फलानि वितरन्ति, नद्यः वहन्ति, मेघाः वर्षन्ति। उक्तं च परोपकाराय वहन्ति नद्यः, परोपकाराय फलन्ति वृक्षाः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरं। क्षमा कुरु। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम्। शास्त्रेषु परोपकार बहुमहत्त्वं गीतमस्ति। उक्तं च अष्टादश पुराणेषु व्यासस्य वचनद्वयं परोपकाराय पुण्याय पापाय परपीडनम्। परोपकारणे सज्जनः परीक्षा भवति। यस्य ज्ञानं शक्ति च परेषां कल्याणार्थं भवति सा एव जनः सज्जनः उच्यते। उक्तं च तदेव। विद्या विवादाय धनं मदाय शक्ति परेषां परपीडनाय खलस्य साधु विपरीतमेतत् दानाय ज्ञानाय च रक्षणाय। जैन दार्शनिक दृष्टया लोकः विद्यमानानि षड्द्रव्याणि परस्परम् उपकारः उपकुर्वन्ति। परस्परोपग्रहो जीवानां शरीर वाङ्मनः प्राणपानः पुद्गलानां गति स्थित उपग्रहौ धर्माधर्मयोर उपकारः आकाशस्य उपगाः वर्तना परिणाम क्रिया परत्व परत्वे च कालस् इति उपकार अस्ति। इति विरामः। जितेन्द्र जैन स्वकीय विषय निपुणतया प्रस्तुतः। जिनेश जैन स्वयं स्वविषयम् अत्र उपस्थापयामि आकारयामि। तस्य विषयः ज्ञानस्य महात्म्यम् आगामी वक्तारं चर्चित जैनः च सज्जं भवितुं निवेदयामि। तज्जयति परं ज्योति समं समस्तैरनन्तपर्यायै
दर्पणतलैव सकला प्रतिफलति पदार्थमालिका यत्र। प्रवर्तमानं संस्कृत संभाषण प्रतियोगितायां मम विषयः ज्ञानस्य माहात्म्यम्। अस्मिन् संसारे ये केचित् जीवाः परिभ्रमन्ति दुःखम् अनुभवन्ति ते स्वस्य अनात्मज्ञतया एव दुःखम् अनुभवन्ति। तेषां दुःखस्य एकमेव कारणम् अज्ञानम् एव। तत् अज्ञानं परिहाराय ज्ञानम् एव एकः प्रदीपः। एतादृशस्य ज्ञानस्य किं स्वरूपं किं तस्य माहात्म्यम् इति ज्ञापनार्थम् अहम् उपस्थितो अस्मि। ज्ञानस्य स्वरूपः स्वपर प्रकाशकः अस्ति। यथा प्रदीपः स्वपरयोः द्वयोः प्रकाशने समर्थः सक्षमः भवति तथैव ज्ञानमपि स्वपरयोः द्वयोः प्रकाशने सक्षमः प्रभुः शक्तः वा। आत्मनः स्वभावम् अपि ज्ञानात्मकम् एव। तथा च उक्तम् आत्मख्यातौ आत्मा ज्ञानं स्वयं ज्ञानं ज्ञानात् अन्यत् करोति किम्। आत्मज्ञानयोः प्रसिद्धत्व प्रसाद्यमानत्वम् एतादृशं सम्बन्धो वर्तते। ज्ञानम् आत्मानं प्रसिद्धीकरणार्थं ज्ञानम् एव सक्षमः। इदं तु ज्ञानस्य वैराग्यस्य एव बलं यत् सम्यग्दृष्टिपुरुषाः विषयसेवने कृते अपि तत् विषयसेवनस्य फलं न अश्नुते। यथा च उक्तं नाश्नुते विषयसेवनेऽपि न स्वं फलं विषयसेवनस्य न। ज्ञानवैभवरागता बलात् सेवकोऽपि तदसावसेवकः। ते सम्यग्दृष्टः पुरुषाः भेदविज्ञानेन सम्यग्ज्ञानेन परपदार्थान् स्वतः भिन्नं ज्ञात्वा तेषु भिन्नं श्रद्धानं कृत्वा स्वस्य स्वभावं गृहीत्वा स्वस्य स्वभावे एव श्रद्धानं ददाति। केचित् एवं कल्पयन्ति यत् ज्ञानेन दुःखं भवति तस्मादेव ते एवं प्रकल्पयन्ति यत् मोक्षे ज्ञानादिगुणानाम् उच्छेदो भविष्यति इत्यादि प्रकारेण ते प्रकल्पयन्ति। किन्तु तेषाम् इदं कल्पना व्यर्थम् एव। ते इदं न जानन्ति यत् दुःखं तु रागेन द्वेषेण मोहेन भवति न तु ज्ञानेन। इदं तु तेषाम् अज्ञानम् एव। तेषाम् अभाज्ञानं महिमा कोऽपि वक्तुं न शमः। यस्मात् यत् ज्ञानेन मोक्षस्य उपायो प्रशस्त भूत्वा मोक्षमार्गः प्रगति भविष्यति तत् ज्ञानं ते विनाशम् इच्छन्ति। तस्मात् ते ज्ञानस्य स्वरूपे सम्यक् न पश्यन्तः। ज्ञानस्य इदं तत् महात्म्यं वर्तते यत् स सर्वान् ज्ञेयान् जानितुं शक्नोति। केवलिनः सर्वान् ज्ञेयान् जानन्तः अपि तेषां ज्ञेयकृत अशुद्धता न वर्तते। अत्र अशुद्धता नाम परद्रव्यस्य संयोगः। तत्र मूलद्रव्य तु कदाचित् अपि अशुद्धं न व्रजति। तथापि ज्ञानस्य एतादृश सामर्थ्यं वर्तते यत् सर्वान् ज्ञेयान् ज्ञात्वा अपि ते ज्ञेयाः ज्ञाने प्रविष्टुं न भवति। ते ज्ञेयाः तु भिन्ना एव सन्ति, ज्ञानं तु भिन्नः एव सन्ति। एतादृश सहज ज्ञेयज्ञायक सम्बन्धो वर्तते। तस्मादेव आचार्याः ज्ञानस्य विषये एतानि विशेषणानि कथयन्ति यत् धीरोदात्तम् अनाकुलम् अत्यन्तधीरम् इत्यादि विशेषणानि। वयं सर्वेपि एतादृश ज्ञानस्य माहात्म्यं ज्ञात्वा स्वस्य ज्ञस्वभावे लीनं भूत्वा मोक्षपदं प्राप्स्यामः इति भावनया विरमामि। अपनी बहुत व्यस्तताओं में से हमें अपना बहुमूल्य समय प्रदान किया। ऐसे आज के समारोह के इस प्रतियोगिता के मुख्य अतिथि
श्रीमान सुरेंद्र कुमार जी पाटनी साहब। विद्यार्थी भली भांति परिचित है, कोई भी अपने स्मारक का कोई भी फंक्शन हो, किसी भी प्रकार की कोई रथ यात्रा वगैरह का आयोजन हो, एकमात्र व्यक्तित्व ऐसा है, उसको एक बात कह दी जाती है उन व्यक्तित्व को, और वो व्यक्तित्व सारे काम को बखूबी से निभाते हैं। विद्यार्थी जानते हैं वार्षिकोत्सव में जो है रथ यात्रा निकलती है या अन्य कोई ऐसे आयोजन होते हैं तो सुरेंद्र जी पाटनी साहब का पूरा सहयोग, हर तरह का सहयोग हमारे इस ट्रस्ट को मिलता है। विद्यार्थियों से परम स्नेह आप रखते हैं और आपने बहुमूल्य समय हमें प्रदान किया। मैं आदरणीय हमारे महाविद्यालय के प्राचार्य पंडित शांति कुमार जी पाटिल जी से अनुरोध करता हूँ आपको ग्रंथ भेंट देकर उनको सम्मानित करें। बहुत बहुत धन्यवाद। महाविद्यालय परिवार की ओर से, ट्रस्ट की ओर से हम आपका बहुत बहुत आभार व्यक्त करते हैं, आपने हमें अपना बहुमूल्य समय दिया। पुनः मैं संचालक महोदय से निवेदन करूंगा पधारें और अपनी इस प्रतियोगिता को गति दें। चर्चित जैन सविषयम् अत्र उपस्थायितुम् आह्वयामि। आगामी वक्तारं शुभम जैनः च सज्जा भवितुं निवेदयामि। शुभम जैनः। नमो जनानां परम सम्मानीय अध्यक्ष महोदय, निर्णायक महोदयाश्च, समस्त सभासदाश्च, इदानीम् अहं भवतां पुरस्तात् मोहशपना विधिम् इति विषयम् अंगीकृत्य किञ्चित् वक्तुमिच्छामि। श्रोतारः सावधानतया शृण्वन्तु। परम विशुद्ध स्वभावी अयम् आत्मा स्वभावेनैव अबन्ध स्वभावी विद्यते, तथापि अनादिकालात् एव पौद्गलिक कर्माणां आत्मनः सह प्रतिक्षणे बंधम जायते। इदं खलु मोहस्य महात्म्यम्। यद्यपि आत्मा स्वरूपेण अकर्ता अभोक्ता च विद्यते, तथापि अनादिकालात् एव आत्मनः सह आत्मा कर्मश्च कर्मफलश्च कर्ता भोक्ता भवति। अयं खलु मोहस्य महात्म्यम्। किम् अस्य मोहस्य सत्यया अभावं भवितुं शक्नोति? आम्, यतोहि दोषावरणयोर्हानि अतिशायनात् हेतुत्वात् मोहस्य सत्यया अभावं भवितुं शक्नोति। तर्हि मोहशपना विधि का? उच्यते आचार्य कुन्दकुन्दे वै प्रवचनसारस्य मध्ये, जो जानदि अर्हन्तं दवत् गुणत् पज्यतेहं सो जानदि अप्पाणं मोह खलु जाति तस्य लयम्। यः अर्हतं द्रव्यत्वेन गुणत्वेन पर्यायत्वेन जानाति सः आत्मानं जानाति, तस्य मोहं खलु लयं याति। अस्तु, मोहस्य क्षपणा विधिम्। अत्र प्रसंगे द्वौ प्रश्नौ संभवतः यत् किम् अर्हन्त परिगायमान काले किम् अर्हन्तेन ज्ञात्वा आत्मना वयमपि ज्ञातुं शक्नुमः? किम् अर्हन्त ज्ञातृत्वात् किम् वयमपि आत्मना ज्ञातुं शक्नुमः? उत्तरं भवति यत् अर्हन्त परिज्ञायमान काले न केवल अर्हन्तं वयं जानीमः, अपितु अर्हन्तवत् आत्मना स्वरूपम् अपि वयं जानीमः। द्वितीय प्रश्नं संभवति यत् अर्हन्तम् इति पर्यायः भवति। किं पर्यायं पर्यायत्वेन ज्ञातुं शक्नोति भवति? यस्। यतोहि अर्हन्तम् अत्र अर्हन्त शब्दं द्रव्य गुणात्मक पदार्थस्य वाचकत्वात् अर्हन्त शब्दस्य पर्यायत्वेन ज्ञातुं भवितुं शक्नोति। अस्तु, तर्हि विषयोत्पन्नो भवति मोहशपना विधि का? द्रव्य गुण पर्याय अस्य स्वरूपं किं भवति? तदुच्यते अन्वयो द्रव्यः, अन्वय विशेषणः गुणः च, अन्वय व्यतिरेकः पर्यायः। एवं प्रकारेण द्रव्यत्वेन गुणत्वेन पर्यायत्वेन च अर्हन्त स्वरूप परिज्ञायमान काले अयं जीवः निश्चयं करोति यत् यथा अयं चैतन्य द्रव्यो अन्वय द्रव्यम अहम अस्मि, तथैव अर्हन्तोपि। यथा अयं चैतन्य गुणात्मक चैतन्य अन्वय आश्रित ज्ञान दर्शनादि गुणाः मम सन्ति, तदैव अर्हन्तस्यापि। यथा मम पर्याय सन्ति तथैव अर्हन्तस्यापि। एवं अर्हन्तस्य परिज्ञायमान काले आत्मनि गुणभेदान पर्यायभेदान अपि अंतर्निहित कृत्वा आत्मानम् एकम् अभेदम् एव ज्ञायते।
एवं अंततो गत्वा सः पुनः कर्तृ कर्म क्रियाभेदन अपि विनष्टं कृतः मोहशपन विधि क्रियते। अतएव वयं सर्वे मोहवाहिनी विजयोपाय प्राप्स्यामः इति भावनया अहं विरमामि। चर्चित जैना स्वकीय विषय निपुणतया प्रस्तुतः। शुभम जैना स्वविषयम् अत्र उपस्थापयितुम् आह्वयामि। अंतिम वक्तारम् अनेकान् जैनः सिद्धं भवितुं निवेदयामि। नमः समय साराय स्वानुभूत्या चकासते चित्स्वभावाय भावाय सर्वभावान्तरच्छिदे। मान्यः अध्यक्ष महोदयः, निर्णायकगण, प्रिय मित्राणि, अद्यतन संस्कृत संभाषण प्रतियोगितायां अहम् आत्मानुभूतिः इति विषयस्य उपरि मम चिन्तनं प्रस्तुतं प्रयत्नं करोमि। तर्हि आत्मानुभूति का, तस्याः स्वरूपा का। अस्मिन् लोके संसारे ये जीवाः सन्ति ते सर्वे शाश्वत परम सुखस्य अभावे दुखिनः सन्ति। तर्हि तेषां सुखस्य कृते आत्मानुभूतिः इति एका एव उपायः अस्ति। तर्हि आत्मानुभूतिः इत्यस्य स्वरूपा का। आत्मानुभूति इत्यस्य अर्थः आत्मनः अनुभूति। अनुभूति इत्यस्य अर्थः अत्र ज्ञानं, दर्शनं, चारित्रम् इत्यादि सन्ति। तथापि आत्मनः अनुभूति इत्यस्य शब्दस्य अर्थः वयम् आत्मज्ञानम्, आत्मदर्शनम्, आत्मचारित्रं, शुद्धोपयोगः, सम्यक्त्वम् इत्यादि संज्ञाभिः अपि वयम् आत्मानुभूतिं कथयितुं शक्नुमः। आत्मानुभूत्या एव वयं सर्वे दुःखानि अभावः कर्तुं शक्नुमः। यथोक्तं न सम्यक्त्वं समं किञ्चित् त्रैकाल्ये त्रिजगत्यपि। सम्यक्त्वं किं? तर्हि सम्यक्त्वम् अर्थात् आत्मानुभूति। आत्मानुभूतिर्विना कोऽपि जीवः सम्यक्त्वम् अर्थात् सम्यक् सुखं प्राप्तुं न कर्तुं शक्नोति। तर्हि आत्मानुभूति इति अस्माकं प्रथमम् आवश्यकं कर्तव्यम् अस्ति। तर्हि अस्माभिः आत्मानुभूति आवश्यकी करणीया। आत्मानुभूति इति वयम् आत्मप्राप्ति इति अपि कथयितुं शक्नुमः। कथं? यथा कापि व्यक्ति अस्ति, तस्य गृहे धनम् अस्ति, परन्तु तस्य ज्ञानं तं नास्ति। तर्हि यावत् तस्य धनस्य ज्ञानं नास्ति तावत् सा व्यक्ति निर्धनवत् जीवनयापनं करोति। परन्तु यदा तं धनस्य ज्ञानं भवति तदा धनं प्राप्ति कथ्यते। तथैव यदा यावत् आत्मनः ज्ञानं न भवति तावत् वयं दुखिनः भवति। तर्हि यदा अस्माकं आत्मनः ज्ञानं भवति तर्हि आत्मप्राप्ति भवति। इति प्रकारेण आत्मानुभूति का स्वरूपा इत्यस्य उत्तर दातव्यं। स्वरूपगुप्त अमृतचन्द्रसूरे आत्मख्यातौ टीकायां कथ्यते यत् आत्मख्याति इत्यस्य अर्थः अपि आत्मानुभूति इति अस्ति। तर्हि ते कथयन्ति आत्मानुभूतिरिति शुद्धनयात्मिकाया ज्ञानानुभूतिरियमेव किलेति बुद्ध्वा आत्मानमात्मनि निवेश्य सुनिष्प्रकम्पम् एकोऽस्ति नित्यमवबोध घनसमन्तात्। तर्हि ते कथयन्ति आत्मानम् आत्मनि सुनिवेश्य स्थापयित्वा आत्मानम् एव ज्ञात्वा आत्मनि अपि उपयोगं स्थापयित्वा स्वस्य कल्याणं कर्तव्यम्। अन्यत्र ते कथयन्ति ऐ कथमपि मृत्वा तत्त्वकौतूहली सन्।
हे बंधो आत्मानुभूति इति कार्यः आवश्यकम् अस्ति तर्हि हे बंधो तस्य तं किमपि कृत्वा कथमपि कृत्वा प्रसंगे मृत्वा अपि आत्मानुभूति इति आवश्यकम् अस्ति। तर्हि अस्माकं सर्वे जनाः कर्तव्य अस्ति इति आत्मानुभूति आवश्यकी करणीयः। जय जिनेन्द्रः। शुभम जैनः स्वकीय विषयः निपुणतया प्रस्तुतः। अंतिम वक्तः अनेकान् जैनः स्वविषयम् अत्र उपस्थापयितुम् आकारयामि। अनेकान् जैनः। वन्दितु सव्यसिद्धे सभापति महोदयः एवं सभायाम् उपस्थिता समस्त महानुभावः मम जय जिनेन्द्रः। प्रस्तुत वर्तमान प्रतियोगिता अंतर्गते मम विषयः दर्शनशास्त्रस्य उपयोगिता। तो दर्शन शब्दः कः भवति? तो द्रष् धातोः करणार्थे ल्युट् प्रत्ययस्य प्रयोगात् दर्शन शब्दः निष्पन्नः अस्ति। तो दर्शन शब्दः निष्पन्नः अस्ति तर्हि शास्त्र शब्द केन अर्थः? तो शास्त्र धातुः शास्त्र शब्द निष्पन्ना भवति। तत् शास्त्रस्य किं प्रयोजनं? तो दर्शनशास्त्रस्य किं प्रयोजनं? तस्य षड्दर्शनाः सन्ति। तेषु जैनदर्शनम् अपि अस्ति। वेदांत अपेक्षाया जैन दर्शनः नास्तिक दर्शनम् अस्ति। परंतु जैन दर्शने अनेके सिद्धान्तः समागतः अस्ति। यत् अनेकान्तस्यादवादः, क्रमबद्धपर्यायः, ईश्वर अकर्तृत्व इत्यादिभिः। अनेकान्तः अनेके अन्तः यस्य सः अनेकान्तः तस्य अनेकान्तः तस्य कथनशैली स्यादवादः अस्ति। तत् ईश्वरकर्तृत्व केन भवति? कः भवति? तो ईश्वर अकर्तृत्व। ईश्वरः कः भवति? ईश्वरः जैन दर्शने अरिहन्तः सिद्धः एव ईश्वरः अस्ति। तत् ईश्वरः अस्ति। ते वीतरागः अस्ति। तो ते वीतरागः अस्ति अनेकान् जैनः स्वकीय विषय निपुणतया प्रस्तुतः। भवन्तः सर्वे कर्तलध्वनिना अस्य उत्साहः वर्धयन्तु। वक्तॄणां क्रमः इदानीं पूर्णो जातः। अतः निर्णायक महोदय श्रीमद् राजधर्मेश्वर महाभागाय निवेदयामि यत् मंचम् आगत्य प्रतियोगिताया विषये स्वकीयं मार्गदर्शनं ददातु। योऽन्तःप्रविश्य मम वाचमिमां प्रक्षुप्तां संजीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात्
विमुच्यते। नमस्तस्मै विष्णवे परमं। यं शैवासमुपासते शिव इति ब्रह्मीति वेदान्तिनो बौद्धा बुद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैनशासनरताः कर्मेति मीमांसकाः सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः। अधिमञ्चं विराजमानाः नैकशास्त्रेषु कृतभूरिपरिश्रमाः अद्यतनकार्यक्रमस्य अध्यक्षाः माननीयाः श्रेयांसजी महोदयाः, अस्य संस्थानस्य सर्वविधकल्याणाय सर्वथा प्रयतमानाः मन्ये न केवलं नाम्ना एव अपितु व्यवहारेण आचारेण सर्वेषां कल्याणाय शान्तिभावनया च शान्तिम् उपस्थापयन्तः शान्तिकुमार महोदयाः, अस्य च संस्थानस्य प्रतिष्ठाभूताः प्रेयांशः छात्राः। सर्वप्रथमं सर्वेभ्यः छात्रेभ्यः साधुवादम् अहं संप्रददे। केवलम् एतदेव वक्तव्यमस्ति, अस्य संस्थानस्य प्रायशः ये अस्माकं प्राक्तनाः आचार्याः सन्ति अथ च ये अत्रत्याः प्राचीनाः आचार्याः सन्ति ते मां जानन्ति। कथमिति चेत् मन्ये 20 वर्षात् प्राग् एव तथाभूतः सम्बन्धः मया अत्र लब्धः, येन अत्रत्याः सर्वेपि छात्राः कर्मचारिणश्च आत्मीभूताः सन्ति इति कृत्वा अत्रत्यानाम् आचार्याणां यथा कथञ्चिदपि मम कृते आदेशो भवति, सहर्षतया अहम अत्र आगच्छामि। प्यारे छात्रों, मैं संस्थान से 22 वर्षों से लगभग जुड़ा हुआ हूँ और इस संस्थान के छात्रों का जो स्वरूप रहा है, मैं केवल आपको इसलिए निवेदन करना चाहता हूँ कि यह संस्थान सामान्य संस्थान नहीं है। यहाँ की प्रतिष्ठा, यहाँ की गरिमा न केवल भारतवर्ष में, विश्व स्तर पर इस टोडरमल संस्थान को जाना जाता है। यहाँ के आचार्यों की प्रतिष्ठा है। और इस प्रतिष्ठा के संस्थापक आचार्य यहाँ के छात्र हैं। यतो हि छात्राः एव भवन्ति तादृशाः येषाम् अध्यापकानां संस्थानानां च आचार्याणां गुरुवर्याणां धर्माणां च प्रचारः तादृशः स्वकीयेन ज्ञानेन छात्राः एव कुर्वन्ति, येषां पताका सर्वत्र प्रसरति। अतः संस्थानस्य तथाभूताः गौरवभूताः गौरवास्पदाः छात्राः भवेयुः इति संस्थानस्य महती भवति चिन्ता। तदर्थमेव भवतां समेषां कृते अत्रत्यैः अध्यापकैः छात्रैः संस्थानकस्य व्यवस्थापकैः सर्वा व्यवस्था क्रियते। अतएव भवतां समेषाम् इदं कर्तव्यम्, अस्य संस्थानस्य यथा नाम भवेत्, यथा प्रतिष्ठा भवेत्, यथा भवतां समेषामपि जीवनं समुन्नतं स्यात्, यथा च स्वस्य राष्ट्रस्य उत्थानं भवेत्, समाजस्य उत्थानं भवेत्। यतो हि एतेषां करणभूताः वयं संस्कृतज्ञाः एव। अद्यतने भारतवर्षे किंवा सम्पूर्णेपि विश्वे भौतिकवादस्य यत् साम्राज्यम् अस्माभिः दृश्यते, तत्र न कुत्रापि नैतिकस्य चर्चा भवति,
न कुत्रापि आचारस्य चर्चा भवति, न कुत्रापि भारतीय संस्कृतेः चर्चा भवति। यत्र कुत्रापि चर्चा भवति तत्र च आधुनिकज्ञैः केवलं विज्ञानमाश्रित्य एव सर्वं कर्तुं समीहन्ते। अतः वैज्ञानिकाः ये आधुनिकज्ञाः भवन्ति ते संस्कृतं प्रति तथा रुचिं न ददति। अतएव भवतां समेषाम् एतत् कर्तव्यमस्ति। यस्माकं संस्थानस्य नाम यथा भवेत्, स्वस्मिन् योग्यता भवेत्, विषयस्य उपस्थापनं कथं स्यात्, अस्माकं वाण्यां कथं तादृशः प्रवाहः, येन प्रवाहेन श्रोतारः ये जनाः भवन्ति ते श्रद्धाधानः तादृशं धर्मं स्वीकुर्युः, तादृशं च ज्ञानं स्वीकुर्युः, येन सर्वेपि भारतीयाः न केवलं विश्वे ये केचनपि जनाः सन्ति ते भारतस्य संस्कृतिं संस्कृतविद्यां प्रति अनुरक्ताः स्युः। अतः भवतां समेषाम् एतादृशः अयं प्रयासः सर्वथा प्रशंसनीयः, श्लाघ्यः, अनुकरणीयस्य वर्तते। यतोहि इदानीं ये केचन छात्राः भवन्ति यथा कथञ्चित् विषयं जानन्ति, परञ्च विषयस्य उपस्थापनं, संस्कृतभाषायां कथं प्रावीण्यं, संस्कृतभाषायाः कथं संरक्षणम्, एतादृशविषये तथा चिन्तनशीलाः न दृश्यन्ते। अतएव कस्यापि भाषायाः सम्यक् ज्ञानं तदा एव वयं कर्तुं सक्षमाः भवेम यदा तस्यामेव भाषायाम् अध्ययनं भवेत्, तस्यां भाषायामेव चिन्तनं भवेत्, तस्यां भाषायामेव व्यवहारो भवेत्। अतः आस्माकीनः अत्रत्यः व्यवहारः संस्कृतमयः स्यात्, अत्रत्यं वातावरणं संस्कृतमयं स्यात्, अत्रत्यं ज्ञानं संस्कृतमयं स्यात्, अत्रत्यम् आचरणं संस्कृतमयं स्यात्। यदि एवं सर्वत्र भवति तर्हि उदाहरणत्वेन वयम् अत्र समुपस्थिताः भवेम। अतः अत्रत्याः ये केचन छात्राः सोत्साहं भागं गृहीतवन्तः, वस्तुतः ते धन्याः, प्रशंसनीयाः। यद्यपि भाषणे शैथिल्यमासीत्, भाषायां तथा प्रवाहः यथा आवश्यकः, यथा च भाषायां संशुद्धि, यथा भाषायां संस्कृतस्य शब्दस्य व्याकरणानुरूपं वाक्यस्य संरचना तत्र आसीत् त्रुटिः। तत्र कारणं किम्? अस्माकं तथा अभ्यासः नास्ति, अस्माकं वाग्व्यवहारे इयं नास्ति। यदि भाषां पठामि चेत् तर्हि विषयस्य ज्ञानं स्वतः एव भवति। अतः अस्माकं चिन्तनमपि संस्कृतेन पुस्तकेन सह, संस्कृतस्य भाषया सह, संस्कृते एव व्यवहारेण कर्तुं वयं सक्षमाः भवेम। अतः अत्रत्यानां सर्वेषामपि छात्राणां विषयस्य उपस्थापनं मन्ये सम्यगेव आसीत्। विषयस्य ज्ञानमस्ति, विषयस्य उपस्थापनं कथं कर्तव्यं, कथं च संस्कृतभाषायाः संरक्षणं कर्तव्यम्, एतत् सर्वम् अस्माकं स्कन्धे एव भारः वर्तते। अतएव अस्य भारस्य सोत्साहेन यदि समापनं स्यात् तर्हि संस्कृतस्य या स्थितिः इदानीं वर्तते सा स्थितिः न भविष्यति। न ज्ञानात् परतरं किञ्चित् इति भवन्तः जानन्ति एव। सम्यक् दर्शनं वा भवति, सम्यक् चारित्र्यं वा भवतु, सम्यक् ज्ञानं वा भवतु, तत्र सर्वप्रथमं यो हि शब्दः स च वर्तते सम्यक् इति। तर्हि सम्यक् यदि पठनं स्यात् तर्हि सम्यक् ज्ञानं स्यात्, सम्यक् यदि ज्ञानं स्यात् सम्यक् भवतां दर्शनं स्यात्, सम्यक् यदि दर्शनं स्यात् तर्हि सम्यक् चरित्रजन्यः भावः स्यात्। अतएव चरित्रजन्येन सम्यक् भावेन सम्यक् व्यवहारो भवति, तदा एव अनुकरणं भवति, तदा एव जनाः अनुकुर्वन्ति। अतः सम्यक् इत्यस्य अयमेव अर्थः। यो हि अस्माकं धर्मः सधर्मः श्रद्धया निष्ठया भावेन अस्माभिः पालनीयः। कस्तावद्धर्मः? छात्राणाम् अध्ययनं तपः इत्येव परमधर्मः। अतएव किं वा भवति, सुखं वा भवति, दुःखं वा भवति, नास्ति चिन्ता, अस्माकम् अध्ययनमेव कर्तव्यं। यथा कथञ्चिदपि गुरूणां सकाशं गत्वा
तत्र शास्त्रस्य अध्ययनं पूर्ण पाण्डित्यम् अस्माभिः कर्तव्यं। शास्त्रस्य यदा अभ्यासः भवति, पारायणं वा भवति, संस्कृतस्य उच्चारणस्य दक्षता भवति, अतः उच्चार्य वक्तव्यं। केचन कथयन्ति मौनेन तावद् अध्ययनं कर्तव्यं, न तावद् मौनेन पठनीयं संस्कृतं वाक्यं। संस्कृतस्य वाक्यम् उच्चारणेन एव पठनीयः पाठनीयस्य। कथमिति उच्चारणजन्यो यो हि दोषः स दोषः। उच्चारणजन्यं ज्ञानं करणतया आत्मनि गच्छति। आत्मनि यो हि उच्चारणगतः दोषः तस्य निवारणमपि स्वयं भवति। अत्र स्खलनं जातम्, अत्र वा एतद् भवति, अत्र अस्माभिः एतादृशः परिष्कारः करणीयः। अतएव यदि एतादृशः अभ्यासः इदानीमेव भवति चेत् तर्हि तादृशः स्वभावः अग्रेपि भवति। अतः भवतां समेषां या इदानीम् अवस्था वर्तते सा अवस्था वर्तते तादृशी अवस्था यत्र यावन्त्यपि ज्ञानानि सन्ति तेषां सर्वेषामपि अधिकरणं भवन्तः स्युः। यतोहि ज्ञानस्य नास्ति सीमा, शास्त्रस्य नास्ति तत्र परिशीलनम्। अतएव ज्ञानं यथा अस्माकं वर्धेत, अध्ययनं अस्माकं यथा वर्धेत, अस्माकं शास्त्रं यथा वर्धेत, अस्माकं छात्राः यथा वर्धेरन्, तथा अस्माकं समेषां प्रयासः कर्तव्यः। अस्माभिः तादृशेव प्रयासेन वयं सर्वे सर्वथा भविष्यामः। नाहं किमपि अधिकं वच्मि, यतोहि इदानीं तथा उपदेशस्य कालः नास्ति, इदानीम् अभ्यासस्य कालः। अतएव गीतायां कथयति प्रथमे एव श्लोके धर्मक्षेत्रे कुरुक्षेत्रे समवेता युत्सवः मामकाः पाण्डवास्यैव किमकुर्वत संजय इति श्लोकतया न केवलं संपूर्णस्य गीताध्ययनस्य आवश्यकता अस्ति, प्रथमे एव श्लोके अर्धपादेन यदि जीवने सम्यक् दर्शनं स्यात्, सम्यक् ज्ञानं स्यात्, सम्यक् चरित्रं स्यात्, तर्हि अस्माकं जीवनं कल्याणमयं भविष्यति। तस्याः गीतायाः इयं पंक्ति कथयति शब्दपरिवर्तनं कुर्वन्तु। धर्मक्षेत्रे कुरुक्षेत्रे इति वर्तते, तत्र जनस्य मानवस्य कस्तावत् धर्मः, परमो धर्मः कः इत्युच्यते चेत् तर्हि तत्र शब्दपरिवर्तनेन अर्थपरिवर्तनं भवति। क्षेत्रे क्षेत्रे धर्मकुरु, धर्मक्षेत्रे कुरुक्षेत्रे इति शब्दः इति वाक्यं वर्तते, परञ्च तस्य शब्दपरिवर्तनं क्रियते चेत् किं भविष्यति? क्षेत्रे क्षेत्रे धर्मकुरु। यस्मिन् क्षेत्रे अहमस्मि तत्र यदि अस्माकं कर्तव्यं निष्ठया कर्तव्यं करिष्यामि चेत् स एव अस्माकं परमो धर्मः। अतः इदानीम् अहं छात्रः अस्मि, छात्राणाम् अध्ययनमेव धर्मः। तत्र किं वा भवति, अत्र किं वा भवति, मार्गे किं वा अस्ति, एतादृशं व्यर्थं मोहात्मकं चिन्तनम् अस्माभिः न करणीयम्, अध्ययनमेव कर्तव्यम्। अतः तत्र दुःखमपि भवति, मनस्वी कार्यार्थी गणयति न च दुःखं न च सुखं। यो हि स्वाभिमानी भवति, यो हि कर्तव्यशीलः भवति, यो हि सर्वं कर्तुं समीहते, स न जानाति न गणयति दुःखं वा न च सुखं। यतो हि अयं संसारः अनित्यः संसरणशीलः। दृश्यन्ते बहुविधाः जनाः, बहुविधानि साधनानि भवन्ति, परञ्च ये मोहग्रस्ताः भवन्ति, ये च अज्ञानिनः भवन्ति, ते संसारस्य वस्तुषु एव नित्यत्वं विधाय सर्वं कामयन्ते। अतः ते एव मूढाः पराभूताः अस्मिन्नेव संसारचक्रे विरमन्ति, अस्मिन्नेव संसारचक्रे परिभ्रमन्ति। अतः वयं सर्वे न तादृशाः। पशवः भवन्ति भोगजीवाः, मनुष्याः भवन्ति कर्मजीवाः, योगजीवाः भवन्ति। अतः योगेऽस्मिन् यत्र अहम् अस्मि अस्माकं किं कर्तव्यम्? अहं गृहे अस्मि, मातॄणां पितॄणां भ्रातॄणां च कृते अस्माकं किं कर्तव्यम्? अत्र अहम् अस्मि, अध्यापकानां कृते मम किं कर्तव्यं? संस्थानं प्रति मम किं कर्तव्यं? छात्राणां सर्वदा एवमेव विचार्य कार्यं कुर्वन्ति चेत् तर्हि तस्य संस्थानस्य स्वतः एव प्रतिष्ठा भवति, आचार्यस्यापि प्रतिष्ठा भवति। यतोहि
यदि छात्राः तादृशाः भवन्ति चेत् तर्हि जानन्तु तत्र वंशत्रयस्य अभिवृद्धिः भवति। समझ रहे हो? यदि एक कोई छात्र बनता है तो अपने 3 पीढ़ियों के नाम को बनाता है या बिगाड़ता है। यदि आप अच्छे होते हो तो लोग चर्चा करते हैं किसका पुत्र है, आपके पिता का नाम होता है। आप बड़े होते हो, आपके पुत्र के लिए कहते हैं कि ये उसका पुत्र है। आपके व्यक्तित्व से 3 पीढ़ियों का व्यक्तित्व निर्धारण होता है। आप बिगड़ते हो, 3 पीढ़ियों का नाम बिगड़ता है। बाप कैसा था, बेटा कैसा हुआ, आपको भी सुनना पड़ेगा, आपके बेटे को भी सुनना पड़ेगा। वही प्रतिष्ठा संस्थान के छात्रों की होती है। जिस संस्थान से छात्र निकलता है, कहाँ का छात्र है, टोडरमल का, नाम सुनते ही परीक्षकों के दिमाग में ये बात आती है कि ये छात्र यहाँ का पढ़ा लिखा है, ये विषय को जानता है, संस्कृत में बोलता है, इसके अध्यापन में अध्ययन में रुचि है। उस प्रतिष्ठा को बनाए रखना आप सबका कर्तव्य है। जिस उद्देश्य से हम यहाँ आए हैं उस उद्देश्य की पूर्ति में हो सकता है कमियां हो, लेकिन उन सबको दूर करते हुए, अपने आचार्यों में श्रद्धा रखते हुए, अपने शास्त्रों में श्रद्धा रखते हुए निष्ठापूर्वक उस कार्य को करें। इसी से हम सबका उत्थान होगा, इसी में हमारा कल्याण है। इसी शुभ संकल्पना के साथ अहम अत्रैव स्ववाणीम उपसंहृत्य स्वकीयम आसनम प्रति गच्छामि। धन्यवादाः सर्वेपि छात्राः। महोदय अस्माकं कृते मार्गदर्शनं कृतवान्। अस्माकं मार्गदर्शनस्य कृते महोदयस्य धन्यवादः। इदानीम् अध्यक्ष महोदयाय श्रीमद् श्रेयांश कुमार महोदयाय निवेदनं यत् मंचे आगत्य प्रतियोगितायाः सन्दर्भे आत्मीय मार्गदर्शनम् एवं प्रतियोगितायाः निर्णयं प्रदानं कुर्वन्तु। अनंत धर्मणस्तत्वं पश्यन्ति प्रत्यगात्मनः अनेकांतमयी मूर्ति ही नित्यमेव प्रकाशता। संस्कृत संभाषण प्रतियोगितायाः इदं सत्रं संजातं। प्रतियोगितायाः निर्णेतारः वरिष्ठाः व्याकरणशास्त्र धौरेयाः डॉक्टर राजधर मिश्र महोदयाः, अस्य महाविद्यालयस्य उपप्राचार्याः मम सुहृद्वरः पंडित शांतिकुमार पाटिल महोदयाः, मुख्यातिथयः गतवन्तः श्रीमन्तः सुरेंद्र पाटनी महोदयाः, उपस्थिताः प्रेयांसः छात्राः। प्रतियोगिता तो संपन्ना। भवन्तः सर्वेपि जैन दर्शन शास्त्रीयाः छात्राः इति कृत्वा सर्वेपि विषयाः जैन दर्शन शास्त्र संबद्धाः आसन्। छात्राणां विषयचयनं कथं जातं, प्रस्तुतिः कथं विधीयते, तत्कृते च कीदृशः अभ्यासः छात्रैः विधेयः इति सर्वं विचारणीयं वर्तते। भवन्तः शास्त्राणि पठन्ति। संस्कृत महाविद्यालयः वर्तते। संस्कृत भाषया भवन्तः उपाधिं गृहीतवन्तः ग्रहीष्यन्ति च। तस्मात् कर्तव्यं भवति यत् संस्कृत भाषयैव शास्त्राणि पठन्तु।
प्राकृत भाषायाः अपि यानि शास्त्राणि सन्ति तेषां शास्त्राणां संस्कृत टीका उपलभ्यते अथवा टीकाः उपलभ्यन्ते तासु बुद्धि निवेशनीया। यदि भवन्तः संस्कृत भाषणे रुचिवन्तः तर्हि भवतां कर्तव्यः भवति यत् प्रत्यहं 5 पृष्ठाः संस्कृत शास्त्राणां भवद्भिः पठितव्याः। यदि मासाभ्यन्तरे एव अभ्यासः प्रचलेत तर्हि संस्कृत भाषणे स्वयमेव प्रतिभा प्रस्फुरति। भाषादोषः बहुलतया दृष्टः, विषयदोषः अपि अदृष्टः इति वक्तुं शक्यते किम्, अथवा विषयः सम्यक् समालोचितः छात्रैः इति वक्तुं शक्यते किम्, विचारणीयम् एतत्। विषयेपि हीनता भाषणे मया अनुभूता। विषयः सम्यक् परिशीलनीयः, न केवलम् एकस्मिन्नेव शास्त्रे अपितु बहुषु शास्त्रेषु विषयः परिशीलनीयः। बहुषु दर्शनेषु मतमतान्तरेषु अपि विषयः परिशीलनीयः स्यात्। तत्र शङ्कापि कार्या। अस्मिन् शास्त्रे इदं लिखितं वर्तते, यदि एवं दिशा विचार्यते चेत् तर्हि कथं स्यात्, यदि मिथ्या स्यात् तर्हि किं, शास्त्राणि वदन्ति सम्यक् एतत्, किन्तु अस्माकं बुद्धौ तत् सम्यक् प्रतिफलति न वा इति ज्ञातुं शङ्का तत्र कार्या। संशयः तत्र अपि कर्तव्यः। संशयस्य समाधानमपि तथैव लब्धुं शक्यते। अध्यक्षस्य कर्म भवति किञ्चित् छात्राः उक्तवन्तः यत् यत् तद् विषयेपि वक्तव्यम्। यदि प्रत्येकं छात्रं विचार्य वक्तुम् अहम् इहे तर्हि कालः नानुमतिं प्रददाति। यतो हि साम्प्रतं 9:30 यावत् कालं गच्छति, तथापि किञ्चित् वच्मि। षडावश्यक निरूपणम् इति विषयं स्वीकृत्य एकः छात्रः अत्र आगत्य उक्तवान्। प्रयासः तेन कृतः। षडावश्यकं किम्, अवसेन क्रियते यत्, अवसेन नाम किम, स्वकीयेन भावेन स्वकीयेन उत्साहेन रुचिबलेन यत् क्रियते तद् अवसेन भवति। पराधीनतया यत् क्रियते तत् आवश्यकं नोच्यते। भवन्तः शास्त्राणि पठन्ति चेत् उत्साहेन पठन्ति, शास्त्राणां पठनम् आवश्यकम्। यदि उपाधि कृते पठन्ति आवश्यकं नास्ति। आवश्यकी वृत्तिः प्रशस्यते। अत्र विषयस्य लक्ष्यं यत् प्रतीयते तदस्ति श्रावकस्य
षडावश्यकानि कानि सन्ति तेषाम् आवश्यकानां विवेचनं यथाविधि कार्यम् अनन्तरं चतुर्विधम् अज्ञानं तत्र अज्ञानं नाम किं मिथ्याज्ञानं नाम अज्ञानम् इति अत्र प्रतिपादितं वस्तुतः त्रीणि ज्ञानानि मिथ्याज्ञानानि उच्यन्ते मतिज्ञानं श्रुतज्ञानं अवधिज्ञानं छात्रेण यदुक्तं तत् मिथ्याज्ञानस्य यानि कारणानि सन्ति तानि अवलम्ब्य अज्ञानम् इति विवेचितं तत्रापि नैपुण्यम् अपेक्षितं वर्तते सर्वज्ञस्य सिद्धिः इति विषयम् अवलम्ब्य प्रोक्तवान् एकः छात्रः सर्वज्ञः नाम किम् सर्वज्ञः अस्माकं पुरतः नास्ति यथा ईश्वरः नास्ति तथा सर्वज्ञोऽपि नास्ति बहवः सन्ति विषयाः अस्माकं कृते परोक्षाः एव यथा परमाणवः सन्ति अस्माकं बुद्धौ प्रत्यक्षभूताः भवितुं नार्हन्ति राम रावणादयाः ये जाताः ऋषवादयाः तीर्थंकराः ये जाताः तेपि अस्माकं प्रत्यक्षाः भवितुं नार्हन्ति तथापि वयं तान् सर्वान् जानीमः कुतः अनुमानबलेन छात्रः उक्तवान् किन्तु अनुमानेन अनुमेयत्वतो सर्वज्ञ सिद्धिः जायते इति साधितुं न समर्थः सः उक्तवन्तः छात्राः श्लोकाः उक्तवन्तः छात्राः गाथाः किन्तु तासां गाथानां श्लोकानां च भावः हृदि समावेशितः स्यात् तर्हि तत्र भाषणे उत्साहः दृश्यते स उत्साहः मया न दृष्टः न्याय विद्या इति विषयम् अवलम्ब्य स छात्रः जानात्येव न स कः न्यायः नए प्रमाणात्मको व्यवहारः न्यायः नयतीति न्यायः कः न्यायः परीक्षा प्रधानो व्यवहारः न्यायः शास्त्रात् शास्त्रेभ्यः किमपि वचनानि आदाय उक्तवान् न्यायः किं भवितुम् अर्हति इति विचारणीयम् यदि विश्लेषणं कृत्वा वयं विचारयामः तर्हि आयः इणगतौ धातुः भवति गत्यर्थकाः ज्ञानार्थकाः इति कृत्वा आयः ज्ञानमेव नितरां ज्ञानं न्यायः स च प्रमाणात्मकोऽपि भवितुमर्हति नयात्मकोऽपि भवितुमर्हति बोधः आयः अस्माभिः न्यायशास्त्रे पठ्यते किं पठ्यते प्रमाणस्य इदं स्वरूपं प्रमाणस्य इमे भेदाः नयस्य इदं स्वरूपं नयस्य नयानां वा इमे भेदाः तेषां प्रयोजनं किं ततः अस्माकं लाभः किम् इत्यपि विचारणीयं न्याय विद्या अस्माकं प्रतिभां स्फारयति तर्कशक्तिः जागृता भवति न्याय विद्यातः सा च शक्तिः जागरणीया बाबा वाक्यं प्रमाणमिति यदि मनसि स्यात् तर्हि भवन्तः न्याय विद्यां नैव स्वीकर्तुं सक्षमाः इति अहं मन्ये दृष्टेर्विषयः इति विषयमपि अवलम्ब्य
उक्तवान् एकः छात्रः विषयः तु अत्यन्तं गभीरः वर्तते। का दृष्टिः, दृष्टेः का आवश्यकता। दृष्टि शब्दः अत्र नयात्मको वर्तते अथवा पर्यायात्मको वा वर्तते अथवा ध्रुवात्मको वा वर्तते इति विचारणीयः। श्रद्धायाः विषयः अपि दृष्टेः विषयः भवितुम् अर्हति। समीचीनम् एतत्। श्रद्धा मिथ्या श्रद्धा सम्यक् श्रद्धा वा इति पक्षः तत्र उपस्थापनीयः। मिथ्यादृष्टीनामपि यः विषयः श्रद्धातव्यः भवति सपि दृष्टेः विषयः अस्ति। सम्यक् दृष्टीनां श्रद्धातव्यः यः विषयः आत्मनः स्वकीयस्य आत्मनः स कीदृशः इति यदि प्रयोजनं स्यात् तर्हि तद्वक्तव्यम्। विषय परिशीलनम् अत्र समीचीनं नैव जातं छात्रेण इति अहं मन्ये। अहिंसा परमो धर्मः इति विषयः अस्ति एकस्य छात्रस्य। तेन उक्तं भाषितम् अस्मिन् विषये। अहिंसा सर्वे अहिंसा विषये सर्वे जानन्ति, हिंसा विषये अपि सर्वे जानन्ति। हिंसाम् अनुभूतवन्तः सर्वे, अनुभवन्ति सर्वे हिंसाम्, अहिंसाम् अनुभवन्ति किम्? धर्मः तु अनुभूयते न तु उच्यते। धर्मः अनुभूति विषयः वर्तते। वयम् अहिंसां जानीमः न जानीमः, अहिंसायाः अनुभूतिः अस्मासु भवति न भवति, कथं न भवति, कथं भवितुमर्हति इत्येवं विचारधारा अपि अत्र समायोजनीया स्यात्। तर्हि भाषणे वैशिष्ट्यं प्रस्फुरेत। प्रमाणम् अथवा प्रमाणस्य स्वरूपम् इति भाषणं तु मम दृष्ट्या अतीव हीनतरः आसीत्। यतोहि तत्र परिभाषणम् एव किञ्चिदिव आगतं, तत्र विचारः अदृष्टः एव। ज्ञानेनैव सुखप्राप्तिः, विषयः तु समीचीनः। ज्ञानेनैव सुखप्राप्तिः इति भाषणमपि भवद्भिः सर्वैः विचारणीयम्। सर्वत्र टिप्पणी इदानीं संक्षेपतयैव विधीयते। मोक्षमार्गः, मोक्षोपायः। यथा सम्यक् दर्शनं सम्यक् ज्ञानं सम्यक् चारित्रं, सम्यक् दर्शन ज्ञान चारित्राणि मोक्षमार्गः इति सूत्रम् अवलम्ब्य छात्राः द्वित्राः उक्तवन्तः आत्मा एव मोक्षमार्गः इति केनापि न प्रोक्तः। तथापि आत्मा एव मोक्षमार्गः शास्त्रेषु उपलभ्यते। तत्र सम्यक् दर्शनं सम्यक् ज्ञानं सम्यक् चारित्रं केन पुरुषार्थेन जायन्ते इत्यपि मोक्षोपायः भवति। आत्मानुभूतिः अपि मोक्षोपायः भवति। छात्रः उक्तवान् आत्मानुभूति विषयम् अवलम्ब्य येन उक्तं सः शुद्धोपयोगः आत्मानुभूतिः। सम्यक्त्वम् आत्मानुभूति, शुद्धोपयोगः आत्मानुभूतिः भवितुम् अर्हति। सम्यक्त्वं तु आत्मानुभूत्या विनैव तिष्ठति।
छायक सम्यक्त्वम त्रिषु भवेषु संसार दशायां भवितुम अर्हति तत्र सर्वत्र अनुभूति न भवति। छायोपशमिक सम्यक्त्वम 66 सागरोपमं यावत् तारतम्येन न सततं भवितुम अर्हति तत्र सर्वत्र अनुभूति न भवति। सम्यक्त्वम अनुभूतितः जायते किंतु तिष्ठति अनुभूतिम विनापि इति शास्त्राणाम आशयः वर्तते। अनुभूत्याः पुरुषार्थेनैव सम्यक्त्वं जायते तत्र अनुभूति पुरुषार्थः ज्ञान बलेन भवति श्रद्धा बलेन वा भवति। युगपद भवति अथवा पूर्वं ज्ञानं भवति अनन्तरं श्रद्धा भवति इति विचारणीयम्। ज्ञानं तत्र पूर्वं भवति। केषां ज्ञानं भवति? आत्मनः ज्ञानं यदा भवति तदेव सम्यक् ज्ञानं भवितुम् अर्हति। शास्त्राणां ज्ञानं केवलं बुद्धिदिशा यदि स्यात् तर्हि तत् सम्यक् ज्ञानं नोच्यते। तर्हि आत्मज्ञानं केनोपायेन भवति? मतिज्ञानेन भवति, श्रुतज्ञानेन वा भवति, अथवा अवधिज्ञानेन मनःपर्ययज्ञानेन केवलज्ञानेन वा भवति। अवधिज्ञानेन मनःपर्ययज्ञानेन आत्मनः ज्ञानं भवितुं नार्हति। यतो हि एतयोः ज्ञानयोः विषयः पौद्गलिकः एव प्रतिपादितः। ते ज्ञाने अस्माकं नैव भवितुम् अर्हतः। इदानीं केवल ज्ञानं तु नास्ति एव। अतः मतिज्ञानं श्रुतज्ञानं वा अस्माकं पार्श्वे वर्तते। तत्र मतिज्ञानेन आत्मानुभूति कथं भवितुम् अर्हति? आत्मा मतिज्ञानेन ज्ञायेत चेत आत्मानुभूति भवितुम् अर्हति। तो आत्मानुभूतेः पुरुषार्थः इंद्रियज्ञानेन संभवति। इंद्रियैः सह संभवति, मनसा वा संभवति, अथवा अतीन्द्रियेण पुरुषार्थेन संभवति। यदि अतीन्द्रियेण ज्ञानेन आत्मानुभूतिर्भवितुम् अर्हति तेन ततः सम्यक्त्वं जायते तर्हि आत्मानुभूतिः मतिज्ञानेन भवति। श्रुतज्ञानेन वा मतिज्ञानं स्यात् तर्हि श्रुतज्ञानं भवितुम् अर्हति। मतिज्ञानं कीदृशमस्ति? तदिन्द्रियानिन्द्रियनिमित्तम् इति सूत्रं प्रोक्तवन्तः उमास्वामिनः। तेन सूत्रेण ज्ञायते मतिज्ञानम् इंद्रियैः मनसा च भवति, जन्यं भवति।